राम सर्वेभ्यः स्वागतम्। वेलकम टू क्लास 16 ऑफ भागवत भाव। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। Let us begin with the new verse number 26. क्वाहं रजः प्रभवः क्वाहं रजः प्रभवः क्वाहं रजः प्रभवः ईशतमः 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 अधिकेऽस्मिन् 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 जातः सुरेतरकुले जातः सुरेतरकुले जातः सुरेतरकुले क्व तवानुकम्पा क्व तवानुकम्पा क्व तवानुकम्पा न ब्रह्मणः न ब्रह्मणः न ब्रह्मणः न तु भवस्य न तु भवस्य न तु भवस्य न वैरमायाः न वैरमायाः न वैरमायाः यन्मेऽर्पितः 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 शिरसि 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 पद्मकरः प्रसादः पद्मकरः प्रसादः पद्मकरः प्रसादः क्वाहं रजः प्रभवगीश क्वाहं रजः प्रभव ईश क्वाहं रजः प्रभव ईश तमोधिकेऽस्मिन् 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 जातः सुरेतरकुले जातः सुरेतरकुले जातः सुरेतरकुले क्व तवानुकम्पा क्व तवानुकम्पा क्व तवानुकम्पा न ब्रह्मणो न तु न ब्रह्मणो न तु न ब्रह्मणो न तु भवस्य न वैरमायाः भवस्य न वैरमायाः भवस्य न वैरमायाः यन्मेऽर्पितः शिरसि यन्मेऽर्पितः शिरसि यन्मेऽर्पितः शिरसि पद्मकरः प्रसादः पद्मकरः प्रसादः पद्मकरः प्रसादः क्वाहं रजः प्रभव ईशतमोऽधिकेऽस्मिन् क्वाहं रजः प्रभव ईशतमोऽधिकेऽस्मिन् क्वाहं रजः प्रभव ईशतमोऽधिकेऽस्मिन् जातः सुरेतरकुले क्व तवानुकम्पा जातः सुरेतरकुले क्व तवानुकम्पा जातः सुरेतरकुले क्व तवानुकम्पा न ब्रह्मणो न तु भवस्य न वैरमायाः न ब्रह्मणो न तु भवस्य न वैरमायाः न ब्रह्मणो न तु भवस्य न वैरमायाः यन्मेऽर्पितः शिरसि पद्मकरः प्रसादः यन्मेऽर्पितः शिरसि पद्मकरः प्रसादः
यन्मेऽर्पितः शिरसि पद्मकरः प्रसादः Whole verse. वाहं रजः प्रभव ईशतमोऽधिकेऽस्मिन् जातः सुरेतरकुले क्वतवानुकम्पा न ब्रह्मणो न तु भवस्य न वैरमायाः यन्मेऽर्पितः शिरसि पद्मकरः प्रसादः नैषा परावरमतिः नैषा परावरमतिः नैषा परावरमतिः भवतः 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 ननु स्यात् ननु स्यात् ननु स्यात् जन्तोर्यथा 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 आत्मसुहृदः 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 जगतस्तथापि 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 संसेवया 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 सुरतरोः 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 इव ते प्रसादः इव ते प्रसादः इव ते प्रसादः सेवानुरूपम् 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 उदयः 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 न परावरत्वम् न परावरत्वम् न परावरत्वम् नैषा परावरमतिः नैषा परावरमतिः नैषा परावरमतिः भवतो ननु स्यात् भवतो ननु स्यात् भवतो ननु स्यात् जन्तोर्यथात्मसुहृदः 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 जगतस्तथापि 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 संसेवया सुरतरोः संसेवया सुरतरोः संसेवया सुरतरोः इव ते प्रसादः इव ते प्रसादः इव ते प्रसादः सेवानुरूपमुदयः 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 न परावरत्वम् न परावरत्वम् न परावरत्वम् नैषा परावरमतिर्भवतो ननु स्यात् नैषा परावरमतिर्भवतो ननु स्यात् नैषा परावरमतिर्भवतो ननु स्यात् जन्तोर्यथात्मसुहृदो जगतस्तथापि जन्तोर्यथात्मसुहृदो जगतस्तथापि जन्तोर्यथात्मसुहृदो जगतस्तथापि संसेवया सुरतरोरिव ते प्रसादः संसेवया सुरतरोरिव ते प्रसादः संसेवया सुरतरोरिव ते प्रसादः
सेवानुरूपमुदयो न परावरत्वम् सेवानुरूपमुदयो न परावरत्वम् सेवानुरूपमुदयो न परावरत्वम् नैषा परावरमतिर्भवतो ननु स्यात् जन्तोर्यथात्मसुहृदो जगतस्तथापि संसेवया सुरतरोरिव ते प्रसादः सेवानुरूपमुदयो न परावरत्वम् एवं जनम् एवं जनम् निपतितं निपतितं प्रभवाहि कूपे प्रभवाहि कूपे कामाभिकामम् कामाभिकामम् अनुयः प्रपतन् अनुयः प्रपतन् प्रसङ्गात् प्रसङ्गात् कृत्वात्मसात् कृत्वात्मसात् सुरर्षिणा सुरर्षिणा भगवन् गृहीतः भगवन् गृहीतः सोऽहं कथन्नो सोऽहं कथन्नु विसृजे तव विसृजे तव भृत्यसेवाम् भृत्यसेवाम् एवं जनन्निपतितम् एवं जनं निपतितम् प्रभवाहि कूपे प्रभवाहि कूपे कामाभिकाममनु कामाभिकाममनु यः प्रपतन् प्रसङ्गात् यः प्रपतन् प्रसङ्गात् कृत्वात्मसात् कृत्वात्मसात् सुरर्षिणा भगवन् गृहीतः सुरर्षिणा भगवन् गृहीतः सोऽहं कथन्नु विसृजे सोऽहं कथन्नु विसृजे तव भृत्यसेवाम् तव भृत्यसेवाम् एवं जनन्निपतितं प्रभवाहि कूपे एवं जनन्निपतितं प्रभवाहि कूपे कामाभिकाममनु यः प्रपतन् प्रसङ्गात् कामाभिकाममनु यः प्रपतन् प्रसङ्गात् कृत्वात्मसात् सुरर्षिणा भगवन् गृहीतः कृत्वात्मसात् सुरर्षिणा भगवन् गृहीतः
कृत्वात्मसात् सुरर्षिणा भगवन् गृहीतः सोऽहं कथन्नु विसृजे तव भृत्यसेवाम् सोऽहं कथन्नु विसृजे तव भृत्यसेवाम् सोऽहं कथन्नु विसृजे तव भृत्यसेवाम् एवं जनन्निपतितं प्रभवाहि कूपे कामाभिकाममनुयः प्रपतन् प्रसङ्गात् कृत्वात्मसात् सुरर्षिणा भगवन् गृहीतः सोऽहं कथन्नु विसृजे तव भृत्यसेवाम् मत्प्राणरक्षणम् मत्प्राणरक्षणम् अनन्त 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 पितुर्वधश्च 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 मन्ये स्वभृत्य मन्ये स्वभृत्य मन्ये स्वभृत्य ऋषिवाक्यमृतम् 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 विधातुम् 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 खड्गं प्रगृह्य खड्गं प्रगृह्य खड्गं प्रगृह्य यदवोचत् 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 असद्विधित्सुः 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 त्वामीश्वरः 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 मदपरोवतु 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 कं हरामि कं हरामि कं हरामि मत्प्राणरक्षणमनन्त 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 पितुर्वधश्च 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 मन्ये स्वभृत्य ऋषिवाक्यम् मन्ये स्वभृत्य ऋषिवाक्यम् मन्ये स्वभिभृत्य ऋषिवाक्यम् ऋतं विधातुम् ऋतं विधातुम् ऋतं विधातुम् खड्गं प्रगृह्य खड्गं प्रगृह्य खड्गं प्रगृह्य यदवोचदसद्विधित्सुः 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 त्वामीश्वरो मदपरः त्वामीश्वरो मदपरः त्वामीश्वरो मदपरः अवतु कं हरामि अवतु कं हरामि अवतु कं हरामि मत्प्राणरक्षणमनन्तपितुर्वधश्च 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 मन्ये स्वभृत्य ऋषिवाक्यमृतं विधातुम् मन्ये स्वभृत्य ऋषिवाक्यमृतं विधातुम् मन्ये स्वभृत्य ऋषिवाक्यमृतं विधातुम् खड्गं प्रगृह्य यदवोचदसद्विधित्सुः खड्गं प्रगृह्य यदवोचदसद्विधित्सुः खड्गं प्रगृह्य यदवोचदसद्विधित्सुः
त्वामीश्वरो मदपरो वतुकं हरामि त्वामीश्वरो मदपरो वतुकं हरामि त्वामीश्वरो मदपरो वतुकं हरामि मत्प्राणरक्षणमनन्तपितुर्वधश्च मन्ये स्वभृत्य ऋषिवाक्यमृतं विधातुं खड्गं प्रगृह्य यदवोचदसद्विधित्सुः त्वामीश्वरो मदपरो वतुकं हरामि. Good. Okay. For today, these verses are enough. We will now I will recite all the 4 verses that we chanted today, from 26 to 29. क्वाहं रजः प्रभव ईशतमोऽधिकेऽस्मिन् जातः सुरेतरकुले क्व तवानुकम्पा न ब्रह्मणो न तु भवस्य न वैरमायाः यन्मेऽर्पितः शिरसि पद्मकरः प्रसादः नैषा परावरमतिर्भवतो ननु स्यात् जन्तोर्यथात्मसुहृदो जगतस्तथापि संसेवया सुरतरोरिव ते प्रसादः सेवानुरूपमुदयो न परावरत्वम् एवं जनन्निपतितं प्रभवाहि कूपे कामाभिकाममनुयः प्रपतन् प्रसङ्गात् कृत्वात्मसात् सुरर्षिणा भगवन् गृहीतः सोऽहं कथन्नु विसृजे तव भृत्यसेवाम् मत्प्राणरक्षणमनन्तपितुर्वधश्च मन्ये स्वभृत्य ऋषिवाक्यमृतं विधातुं खड्गं प्रगृह्य यदवोचदसद्विधित्सुः त्वामीश्वरो मदपरो वतुकं हरामि. Those are the verses for today.